ब्राह्मणो समगमासीत् बाहुराजन्यकुटः पूर्वोत्तरसेत्वैत्यः अध्यात्मजोत्रो जायत चन्द्रमामनजोत्यादः चक्षुसूर्यो जायत उगान्द्रश्चाग्निश्च प्राणाद्वायो जायत नाम्या आदिर्नैकम् वैस्तोर्यो समवर्तत अध्यामोमर्तनस्तोत्रानु तदा लोकान् अकल्पयन् एताः वेदं वरजं महान्तम् आदित्यनन्दमदस्तुवारे सर्वाणि लोकानि तुच्यनीरः सामानि वर्तमानि वदन्यरास्ते दादा प्रस्ताद्मुदाजहार चक्रप्रविद्वान् प्रतिदत्तरस्रः तामेवं विद्वान् अमुदयः भवति नान्यत्पन्थायनाय विद्यते यैतेन क्रमैदन्तदेवाः तान् धर्मान् प्रथमाज्ञानन्न चेहनागं महिमानस्यन्ते प्रभूते राज्यास्सन्तिदेवाः अध्यस्तम्भोणं पगव्येनाश्च विश्वकर्मणः समवर्तनानि तत्तद्वष्टान् विरुद्धोमेति उत्परियष्टविश्वमाजानुमन्त्रीः वेदाः वेदं पर्यं महान्तम् आदित्यवर्गं तत्परस्तात् तामेवं वेद्वान् अमुदयः भवति नान्यत्पन्थः विद्यते यनाय पर्यावस्तुनिर्भे अन्तः अजायमानो भवतां जाहते तच्छरीराः प्रजां प्रियोनिम् हरिजेनां परमिच्छन्नवेदनः यो देवेभ्य आदवहि यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्जाय ब्राह्मये तं ब्राह्मण्यन्तः देवाग्रेदप्रमन्न तत्रैवं ब्राह्मणोऽभ्यान् स देवाधन्वने ईश्वरेऽस्मै समत्योः अहोरात्रे मास्वे नक्षत्राणि लोकम् अस्मिन्नव्यात्तम् इष्टं मनियान अमं मनियान सर्वं मनियान तक्षण्यो रामणेमहे राधन्यज्ञाय राधन्यज्ञपतये वेयीये स्वस्तिरस्तुनः स्वस्तिरमानयेभ्यः ओद्वैद्यजातभेदजन्म तन्नो अस्मद्भवते कुञ्जलस्पदे ॐ शान्तिः करण्यवर्णां हरणीं समकरनिलस्रजां इन्द्राकरणये लक्ष्मीं जातवेदो ममावः तां महावः जातवेदो लक्ष्मीमनमगामिनी यस्यां हरण्यभिन्द्यैन्द्राविष्टं मुनिजानहम् अश्वभूर्वामनवद्यामज्जनादप्रबोधनीं प्रियं देवीं स्मये देवादेवीं कृतां तान्दोद्रामहरणिप्रागारामाध्याजुरन्दीं दुत्तां नक्तैन्दीं पद्मे स्थिरां मकोन्नां योगप्रिये श्रियं चन्द्रां